स्वाहा महागणपतये नमः महालक्ष्मी अम्बिकाय नमः सद्गुरु साईनाथ परब्रह्मणे नमः भैरवानाथ नमः पूर्णाभिषाम्बिकासमेताय हरिहरकृष्ण अजनाथ स्वामिने नमः सुदर्शन महाविष्णवे नमः वेदसर्वदाने पुराणं अष्टकर्तानं महानैवेद्यं श्रीरामः श्रीरामचन्द्रार्थान् आदमन्याने समर्पयामः। சைடில் போங்க. ஓம் யோமவ்யாபனே நமः ஓம் யோமரூபாய நமः ஓம் சர்வஜாமி நமः ஓம் சிவாய நமः ஓம் அநாதாய நமः ஓம் அநாத்ரதாய நமः ஓம் நிர்வாத நமः ஓம் சாஸ்வதாய நமः ஓம் யோகபீடே சம்ஸ்ருதாய நமः ஓம் நித்யயோகினே நமः ஓம் ஞானாபாதாய நமः ஓம் பரமேஸ்வர வராய நமः ஓம் सर्वप्रभवे नमः ॐ भवाय नमः ॐ सर्वाय नमः ॐ ईशान्यमूर्धाय नमः ॐ दक्षिणवक्त्राय नमः ॐ अघोरहृदयाय नमः ॐ वामदेवगुह्याय नमः ॐ सत्योजातमूर्तये नमः ॐ हृदयाय वामिने नमः ॐ।